श्रिद्य वृषात्रीश चरणो चरणं श्रीते अस्मत् गुरुभ्यो नमः अस्मत् परम गुरुभ्यो नमः अस्मत् सर्व गुरुभ्यो नमः अस्मत् परमेष्ट गुरुभ्यो नमः गुरुभ्यश्च तद्गुरुभ्यश्च नमो वाकमदीमहे वृणीमहे च तद्राद्यो दंपती जगदंपती शुक्लां भरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नं तिथदं विश्वक्सेनं तमाश्रयेत् अंदर ఒక్కసారి భగవన్నామ స్మరణ చేసుకోండి గోవింద గో మీ తల్లిదండ్రులను గురువులను కులదైవాన్ని ఒక్కసారి స్మరించుకోండి ఇష్టదైవాన్ని స్మరించుకోండి అలాగే అలమేల మంగా సమయతుడైనటువంటి వెంకటేశ్వర స్వామి వారిని కలియుగ దైవమైనటువంటి శ్రీనివాసుని ఒక్కసారి మనస్ఫూర్తిగా ధ్యానం చేసుకోండి సంకల్ప విధానం తెలిసిన వారు ప్రాణాయామాలు చేసుకొని నేను చెప్పేటువంటి మంత్రాలు చెప్పగలిగితే మీరు కూడా ఉచ్చరించుకోండి తెలియవాలు భగవద్ ధ్యానంలో ఉండండి ఆ సమయం వచ్చినప్పుడు మీ గోత్రనామాదులు చెప్పమంటాను అప్పుడు మీరు స్మరించుకోవచ్చు అందరూ ఒక్కసారి భగవద్ ధ్యానం చేసుకోండి గోవింద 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 అస్య శ్రీ భగవతో మహాపురుషస్య విష్ణు రాజ్ఞయ ప్రవర్తమానస్య अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्भूद्वीपे भारतवर्षे प्रतगण्डे शकाब्दे मेरोर्दक्षिणदिक्पाके कृष्णाकावेरियोर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी उत्तरदिक्पाके पद्मसरोवरीतीर्थसमीपे शुकपुर्यग्रहारे अस्मिन् वर्तमाने व्यवहारिकजान्ध्रमाणेन प्रभवादिषिष्ठिश्री विजयाभ्युदयनाम संवत्सराणामध्ये मङ्गलकरशोभकृतनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे षष्ट्यां शुभदितौ वासरः स्थिरवासरयुक्तायां उभ्भानक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायां अस्यां शुभदितौ अस्य यजमानस्य गोत्रोद्भवस्य अंदरू मी गोत्रमु मी पेरु मी वाल्ल पेर्लु पिल्लल पेर्लन्नी कूडा ओकसारी स्मरण चेसुकोंडी एल्लारू गोत्रं पेरु नक्षत्रं एल्ला स्मरण मनिकोंगो सब लोग आपका गोत्र नाम स्मरण कीजिए ममा चेप्पंडी ममा बोली ममा सह कुटुंबस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम धर्मार्थकाम मोक्ष चतुर्विध बलपुरुषार्थ सिद्ध्यर्थम धनकनक वस्तुवाहनाभिवृद्ध्यर्थम राजत्वारे सर्वकार्यानुकूल सिद्ध्यर्थम लोकक्षेमाभिवृद्ध्यर्थम राजराष्ट्राभिवृद्ध्यर्थम विशेषतः మీరు ఏ సంకల్పంతో అమ్మవారికి ఈ కైంకర్యాన్ని నిర్వర్తిస్తున్నారో నిర్వర్తించదలుచుకున్నారో ఆ యొక్క సంకల్పాన్ని ఒక్కసారి మనస్ఫూర్తిగా ప్రార్థించుకోండి అమ్మవారికి
विनविंचुकोंडी एदालनिंगे इंद कल्याणोत्सव मंडलीलो अंद संकल्पत्त ओरु वाडी तयारुकु विज्ञापनम पण्णुंगो जिस कामना के लिए आप माताजी को ये कल्याणोत्सव कर रही है उस कामना का एक बार स्मरण कीजिए। अंदर चपंडी मम मनोभीष्ट फल सिद्ध्यर्थम उत्तरोत्तराभिवृद्ध्यर्थम प्राप्तितलक्ष्मी चिरकाल संरक्षणार्थम अप्राप्तितलक्ष्मी प्राप्त्यर्थम श्री अलर्मेल मंगा समेत श्रीनिवास नित्य कल्याण महोत्सव आचार्य अनेन सहायेन करिष्ये। ఒకసారి భగవ ధ్యానం చేసుకొని గోవిందా ఒక గంట సేపు అమ్మవారి కైంకర్యం ఉంటుంది। అందరూ లౌకికమైనటువంటి విషయాలు పక్కన పెట్టి భగవ ధ్యానంతో అమ్మవారి కైంకర్యాన్ని వీక్షించండి।
वज्रः वै स्फ्यः
वज्रमेव अस्मै हरति शरमयम् शरमयमिति शरमयम् शृणात्येव एनं वैभीदकः भिनत्ति एवैनम् बार्हस्पत्यगं शिति पृष्ठम् पृष्ठमिति शिति पृष्ठम् भेदग्रामकामः रामकाम इति ग्रामकामः कामयेत पृष्ठम् समानानागस्याम् इति बृहस्पतिम् एव स्वेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति सः एव एनं पृष्ठम् समानाना अङ्करोति ग्रामे ग्राम्येव भवति शिति पृष्ठ भवति पृष्ठ इति शिति पृष्ठः बार्हस्पत्यो हि एष देवतया समृद्ध्यै पौष्णम् समृद्ध्या इति समृद्ध्यै पौष्णग्श्यामम् श्यामलभेत अन्नकामः अन्नकामोऽन्नम् अन्नकाम इत्यन्नकामः अन्नं वै पोषा पोषणम् पोषणमेव एव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति सः एव अस्मै अन्नम् अन्नं प्रयच्छति यच्छत्यन्नादः अन्नाद एव अन्नाद इत्यन्नादः एव भवति श्यामः श्यामो भवति एतद्वै अन्नस्य रूपम् रूपकं समृद्ध्यै समृद्ध्यै मारुतम् समृद्ध्या इति समृद्ध्यै मारुतम् प्रश्निम् प्रश्निमा लभेत अन्नकामः अन्नकामोऽन्नम् अन्नकाम इत्यन्नकामः अन्नं वै मरुतः मरुतो मरुतः मरुत एव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति ते एवास्मै अन्नम् अन्नं प्रयच्छन्ति सञ्जन्नादः नाद एव नाद इत्यन्नादः एव भवति प्रश्नेद्भवति एतद्वै अन्नस्य रूपम् रूपकं समृद्ध्यै समृद्ध्या ऐन्द्रम् समृद्ध्या इति समृद्ध्यै ऐन्द्रमरुणम् अरुणमालभेत इन्द्रियकामः इन्द्रियकाम इन्द्रम् इन्द्रियकाम इति इन्द्रियकामः इन्द्रमेव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावति सः एवास्मिन् इन्द्रियं दधाति इन्द्रियाव्येव भवत्यरुणः भ्रूमान् भ्रूमान् भवति भवत्येतत् इन्द्रस्य रूपकं समृद्ध्यै सावित्रा समृद्ध्या इति समृद्ध्यै उपद्भस्तमित्युपद्भस्तालभेत सनिकामसविता इति सनिकामः सविता वै प्रसवानामीश ईशे सवितारम् सवितारमेव एव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः एव अस्मै अस्मै सनिम् सनिम् प्रसुपति दानकामा दानकामा अस्मै दानकामा इति दानकामः अस्मै प्रजाः प्रजा भवन्ति प्रजा इति प्रजाः उपद्भस्तः भस्तो भवति हस्त इत्युपद्भस्तः भवति सावित्रः सावित्रो हि एषः देवतया समृद्ध्यै समृद्ध्यै वैश्वदेव समृद्ध्या इति समृद्ध्यै वैश्वदेवं बहुरूप वैश्वदेवमिति वैश्वदेवं बहुरूपमा बहुरूपमिति बहुरूपम् आलभेतान्नकामः अन्नकामो वैश्वदेव अन्नकाम इत्यन्नकामः वैश्वदेवं वैश्वदेवमिति वैश्वदेवं वा अन्नम् अन्नं विश्वान् विश्वानेव
देवान भागधेयेनेति भागधेयेना भावते एवास्मि अन्नम् प्रयच्छन्ति छन्त्यन्नादः अदः भवति वैश्वदेवं बहुरूपम् ग्रामकामो वैश्वदेवा ग्रामकामैति ग्रामकामः वैश्वदेवा वैश्वदेवा इति वैश्वदेवा सजाताः जाता विश्वान् जाता इति स जाताः विश्वानेव एव देवान् देवान् स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावते धावति ते एवास्मै सजातान् प्रयच्छन्ति प्रयच्छन्ति ग्रामे ग्राम्येव भवति भवति बहुरूपः भवति बहुरूप इति बहुरूपः भवति बहुदेवत्यः बहुदेवत्यो हि बहुदेवत्य इति बहुदेवत्यः एषः एष समृद्धे समृद्ध्यै प्राजापत्यम् समृद्ध्या इति समृद्धे प्राजापत्यं तु परम् प्राजापत्यमिति प्राजापत्यः प्राजापत्य इति प्राजापत्यः पुरुषः पुरुषः प्रजापतिः प्रजापतिः खलु प्रजापतिरिति प्रजापतिः वेदस्य आज्ञातमिव आज्ञातमित्यनाज्ञातम् योगामयते आमयति प्रजापतिम् प्रजापतिमेव प्रजापतिमिति प्रजापतिम् एव स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति सः एवैनम् एनम् तस्मात् श्रामात् रामान् मुञ्चति मुञ्चति तु परः भवति भवति प्राजापत्यः राजापत्यो हि राजापत्य इति प्राजापत्यः एषः एष देवतया देवतया समृद्ध्ये समृद्ध्या इति समृद्ध्यै षट्कारो वै षट्कार इति वषट्कारः गायत्र्यै गायत्र्यै शिरः शिरो अच्छिनत् अच्छिनत्तस्यै रसः ततः परा अपतत्तम् बृहस्पतिः बृहस्पतिरुपा गृह्णात्सिति पृष्ठा वशाति सिति पृष्ठा वशा भवत् अभवद्यः यो द्वितीयः परापतत् परापतत्तम् परापतदिति परा अपतत् मित्रावरुणौ मित्रावरुणाविति मित्रावरुणौ वा गृह्णीता गृह्णीतागुंसाद्विरूपा भवत् अभवद्यः तृतीयः परापतते परापतत्तम् परापतति परा अपतते विश्वे देवा देवा उपा उपा गृह्णन् गृह्णन् सा बहुरूपा बहुरूपा वशा वेदि बहुरूपा वशा भवत् अभवद्यः चतुर्थः परापतते परापतत्सः परापतदिति परा अपतते पृथिवीं प्राविशत् सत्तं बृहस्पतिः बृहस्पतिरभिः गृह्णात् गृह्णादस्तु देवाय अयं भोगाय भोगायते इति सः सौक्षवशः उक्षवस इत्युक्षवसः
अभवद्यते लोहितम् लोहितम् परापतते परापतत्तत् परापतति परा अपतते रुद्रः उपागृह्णात् अगृह्णात् सा रौद्री रौद्री रोहिणी रोहिणी वशा भवते अभवत् बार्हस्पत्या बार्हस्पत्यागम् सिति पृष्ठा सिति पृष्ठा वा सिति पृष्ठामिति सिति पृष्ठा आलभेता ब्रह्मवर्चसकामः ब्रह्मवर्चसकामो बृहस्पतिम् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः बृहस्पतिमेव देवस्वेन भागधेयेन भागधेयेनोपा भागधेयेनेति भागधेयेन उपधावते धावति सः एव एवास्मिन् अस्मिन् ब्रह्मवर्चस ब्रह्मवर्चसं दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चस दधाति ब्रह्मवर्चसि ब्रह्मवर्चस्येव ब्रह्मवर्चसीति ब्रह्मवर्चसि एव भवति छन्दसाम् छन्दसाम् वै एषः एष रसः यत् यद्वशा रसः रस इव खलु खलु वै
वरसेना रसेन रसम रसम ब्रह्म वर्चसम ब्रह्म वर्चसम अव ब्रह्म वर्चसमिति ब्रह्म वर्चसम अवरुन्धे रुन्धे मैत्रा वरुणे मैत्रा वरुणी द्विरूपा मैत्रा वरुणेमिति मैत्रा वरुणे विरूपामा विरूपामिति द्विरूपा आलभेत लभेत वृष्टिकामः वृष्टिकामो मैत्रम वृष्टिकाम इति वृष्टिकामः मैत्रम वै अहः अहर्वारुणी वारुणी रात्रिः रात्रिरहो रात्राभ्या अहोरात्राभ्यां खलु अहोरात्राभ्यामित्यहः रात्राभ्या खलु वै वै पर्जन्यः पर्जन्यो वर्षति वर्षति छन्दसः मित्रावरुणाविति मित्रावरुणौ स्वेन भागधेयेन भागधेयेनोपा भागधेयेनेति भागधेयेन उपधावति धावति तौ एवास्मै अस्मै पर्जन्यम् अस्मा अहोरात्राभ्याम् पर्जन्यम् अहोरात्राभ्यामित्यहः रात्रा पर्जन्यं वर्षयतः वर्षयतश्छन्दसः छन्दसाम् वा एषः एष रसः रसो यत् यद्वसा वशा रसः रसैव इव खलु खलु वै वै वृष्टिः वृष्टिश्छन्दसा छन्दसामेव एव रसेन रसेन रसम् रसम् प्रजाम् रसम् रसंवृष्टिम् वृष्टिमवाम् अवरुन्धे रुन्धे मैत्रा वरुणी मैत्रा वरुणीन् द्विरूपा मैत्रा वरुणीमिति मैत्रा वरुणे विरूपामा विरूपामिति द्विरूपा आलभेत लभेत प्रजागामः प्रजाकामो मैत्रम् प्रजागाम इति प्रजागामः मैत्रम् वै अहर्वारुणी रात्रिः रात्रिरहो रात्राभ्याम् रात्राभ्यां खलु अहोरात्राभ्यामित्यहः रात्राभ्या खलु वै वै प्रजाः प्रजा इति प्राजाः जायन्ते जायन्ते मित्रावरुणौ मित्रावरुणावेव मित्रावरुणाविति मित्रावरुणौ एव स्वेन स्वेन भागधेयेन भागधेयेनोपा भागधेयेनेति भागधेयेन उपधावति धावति तौ एवास्मै अहोरात्राभ्याम् प्रजाम् अहोरात्राभ्यामित्यहः रात्राभ्याम् प्रजाम् प्रजामिति प्राजा प्रजनयतः प्रजनयतश्छन्दसा छन्दसाम् वै एष रसः यद्वशा रसः रस इव खलु खलु वै प्रजा प्रजा छन्दसा प्राजा छन्दसामेव रसेन रसेन रसम् रसम् प्रजा प्रजामव प्रजामिति प्राजा अवरुन्धे वैश्वदेवी वैश्वदेवीम् बहुरूपा वैश्वदेवीमिति वैश्वदेवी बहुरूपामा बहुरूपामिति बहुरूपा आलभेत वेदान्नकामः अन्नकामो वैश्वदेवम् अन्नकाम इत्यन्नकामः वैश्वदेवम् वै वैश्वदेवमिति वैश्वदेवम् वा अन्नम् अन्नम् विश्वानेव देवान् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावति ते एवास्मै अस्मा अन्नम् अन्नम् प्रायच्छन्ति जन्नादः अन्नाद एव अन्नाद इत्यन्नादः एव भवति छन्दसा छन्दसाम् वै एषः एष रसः यद्वशा रसः रस इव खलु खलु वै अन्नम् अन्नम् छन्दसामेव एव रसेन रसेन रसम् रसमन्नम् अन्नमव अवरुन्धे वैश्वदेवी वैश्वदेवीम् बहुरूपा वैश्वदेवीमिति वैश्वदेवी बहुरूपा बहुरूपामिति बहुरूपा आलभेत ग्रामकामः रामकामो वैश्वदेव रामकाम इति ग्रामकामः वैश्वदेव वै वैश्वदेव
इति वैश्वा देवा वैस जाता जाता विश्वान जाता इति सा जाता विश्वानेव देवान देवान स्वेना स्वेना भागधेयेना भागधेयेनोपा भागधेयेनेति भागधेयेना उपधावते धावति ते एवास्मै अस्मै सजाता सजातान प्रा सजातान इति सा जाता प्रयच्छन्ति यच्छन्ति ग्रामे ग्राम्येव एव भवति भवति छन्दसा मयि वा एषः रसः रसो यत् वशा रसः रसैव इव खलु खलु वै स जाता सजाताश्छन्दसा जाता इति सा जाता रसम सजातान जातानिति सा जातान अवरुन्धे रुन्धे बारहस्पत्यम उक्षवशमित्युक्षवशम आलभेता ब्रह्मवर्चसकामो बृहस्पतिम् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः बृहस्पतिमेव स्वेन भागधेयेन भागधेयेनोप धेयेनेति भागा धेयेन उपधावते धावति सः एवास्मिन् अस्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसि ब्रह्मवर्चस्येव ब्रह्मवर्चसीति ब्रह्मवर्चसि एव भवति प्रतिवशम् एषः चरति चरति यत् यदुक्षावशः वसैव इव खलु खलु वै ब्रह्मवर्चसं ब्रह्मवर्चसं वशेन ब्रह्मवर्चसमिति ब्रह्मवर्चसं वशेनैव एव वशं वशं ब्रह्मवर्चसं ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसं अवरुन्धे रौद्री रौद्रीगं रोहिणी रोहिणी मा लभेत अभिचरन् रुद्रम् भेजरण्य रुद्रमेव स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावति तस्मै अस्मा एवैनम् एनमा आवृष्टति राजगे राजगार्तिम् आर्तिमा आर्च्छति रोहिणी रोहिणी भवति रौद्री रौद्रीः एषा देवतया समृद्ध्यै इति समृद्धिः यो यूपः भवति भवति वज्रः वज्रो वै वैस्भ्यः वज्रम् वज्रमेव अस्मै प्रहरति हरति शरमयम् शरमयम् वर्हे शरमयमिति शरमयम् शृणाति शृणात्येव एनम् वैभीदकः वैभीदक इद्मःभिनत्ति भिनत्येव एवैनम् एनमित्येन असावादित्यः आदित्यो न अरोचत तस्मै देवाः देवाः प्रायश्चित्तिम् प्रायश्चित्तिमैच्छन् तस्मैरागं सौरी वशामालभन्त तयैवास्मिन् रुचम् रुचमदधुर्यः ब्रह्मवर्चसकामः ब्रह्मवर्चसकामस्यात् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः स्यात् तस्मै एतागं सौरी सौरेगश्वेता श्वेतां वशामालभेत अमुमेव आदित्यग्स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन धावति धावति सः एवास्मिन् ब्रह्मवर्चसं ब्रह्मवर्चसं दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसि ब्रह्मवर्चस्येव ब्रह्मवर्चसेति ब्रह्मवर्चसि एव भवति वैलुवः वैलुवो यूपः भवति भवत्यसौ असौ वै आदित्यः आदित्यो यतः यतो जायत जायत ततो बिल्वः बिल्ववत् उदतिष्ठत् तत्सयोनि तयोऽन्येव एव ब्रह्मवर्चसं ब्रह्मवर्चसमव ब्रह्मवर्चसमिति ब्रह्मवर्चसं वरुन्धे ब्राह्मणस्पत्यां बभ्रुकर्णे ब्राह्मणस्पत्यामिति ब्राह्मणः पत्यां बभ्रुकर्णीमिति बभ्रुकर्णी आलभेदा भेताभिचरन् अभिचरन् वारुणः अभिचरन्नित्यभिचरन्
वारुणंदसकपालं पुरस्तात् पुरस्तान्निहि अपेत् वरुणेन एव भ्रातृव्यं ग्राहयित्वा ब्रह्मणा शृणुते बभ्रुकर्णी भवति बभ्रुकर्णीति बभ्रुकर्णी एतद्वै ब्रह्मणः ब्रह्मणो रूपं रूपकं समृद्धैस्त्यः समृद्धैति समृद्धैः यो यूपः भवति भवति वज्रः वज्रो वैस्त्यः वज्रं वज्रमेव अस्मै प्रहरति हरति शरमयं शरमयं शरमयमिति शरमयं शृणात्येव एनं वै भेदकः भिनत्ति एवैनम् एनं वैष्णवं वा मनम् आलभेत यज्ञः उपनमे एत विष्णुः उपनमेदित्युपानमे एत यज्ञः विष्णुमेव स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावते भावति सः तावेव स एव एवास्मै अस्मै यज्ञं यज्ञं प्रयच्छत्युपेन यज्ञः नमति वामनः मनो भवति भवति वैष्णवः शेषः देवतया समृद्ध्यै समृद्ध्या इति समृद्ध्यै वडबमालभेद पशुकामः पशुकाम इति पशुकामः वै पशूनां मिथुनानां प्रजनयिता प्रजनयितेति प्रजनयिता स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति भावति सः एव अस्मै पशून् मिथुनान् प्रजनयति प्रजा प्रजेति प्रजा एतस्मिन् बसवः बसवः प्रविष्टाः प्रविष्टा इति प्रविष्टाः एष पुमान् वडवः साक्षादेव एव प्रजा प्रजामिति प्रजा वसो नवा वरुन्धे मैत्रग्श्वेतम् आलभेत ग्रामे ग्रामे संयत्ते ग्रामे यत्ते मित्रमेव स्वेन भागधेयेन भागधेयेनेति भागधेयेन भावति सः एवैनम् मित्रेण संसन्नयति विशालः रोचनो रोचमानः शोभनः शोभमानः कल्याणः
ప్రజాపత్యం కృష్ణ ప్రజాపత్యమితి ప్రజాపత్యం కృష్ణమాలభేత వృష్టిగామః ప్రజాపతిః వృష్టిగామైతి వృష్టిగామః ప్రజాపతిర్వై ప్రజాపతిరితి ప్రజాపతిః వృష్ట్యా ఈశే ప్రజాపతిం ప్రజాపతిమేవ ప్రజాపతిమితి ప్రజాపతిం ఏవ స్వేన స్వేన భాగధేయేన భాగధేయేనోప భాగధేయేనేతి భాగధేయేన ఉపధావతి భావతి సః ఏవ ఏవాస్మై అస్మై వర్జన్యం వర్జన్యం వర్షయతి వర్షయతి కృష్ణ కృష్ణో భవతి భవత్యేతత్ ఏతద్వై వృష్ట్యై రూపం రూపకం రూపేణ రూపేణైవ ఏవ వృష్టిం వృష్టిమవ అవరుంధే శబలః శబలో భవతి భవతి విద్యుతం విద్యుతమేవ విద్యుతమితి విద్యుతం ఏవ మే జనయిత్వా జనయిత్వా వర్షయతి వర్షయత్యవ శృంగః శృంగో భవతి భవతి వృష్టిం వృష్టిమేవ ఏవాస్మై అస్మైని యచ్ఛతి యచ్ఛతి ఇతి యచ్ఛతి వరుణగం సుషువానం సుషువానం అన్నాద్యం అన్నాద్యం అన్నాద్యమిత్యన్నాద్యం నోపానమతే నమత్సః ఏతాం పరుణీం కృష్ణాం వశామ పశ్యతే పశ్యత్తాగస్వాయై స్వాయై దేవతాయై ఆలభత ఆలభత తదః తతో వై తమన్నాద్యం అన్నాద్యమిత్యన్నాద్యం పానమతే అనమద్యం యమలం అలమన్నాద్యాయ అన్నాద్యాయ సంతం అన్నాద్యాయేత్యన్నాద్యాయ అన్నాద్యమిత్యన్నాద్యం నోపనమే ఏత ఉపనమేత్సహ ఉపనమేదిత్యుపనమే ఏత ఏతాం పరుణీం కృష్ణాం వశాం ఆలభేత వరుణమేవ స్వేన స్వేన భాగధేయేన భాగధేయేనోప భాగధేయేనేతి భాగధేయేన ఉపధావతి భావతి సః ఏవ ఏవాస్మై అన్నం అన్నం ప్రయచ్చతి యచ్చత్యన్నాదః అన్నాద ఇత్యన్నాదః ఏవ భవతి భవతి కృష్ణ భవతి భవతి వారుణీ వారుణీ ఏషా దేవతయా దేవతయా సమృద్ధ్యై సమృద్ధ్యై మైత్ర సమర్థ్య ఇతి సమృద్ధ్యై మైత్రగ్గ శ్వేత శ్వేతమాలభేత భేతవారుణం వారుణం కృష్ణ ఔషధీనాంచీనాపహోపాంచీవామో మిత్రవరుణావితి మిత్రవరుణౌ స్వేన భాగధేయేన భాగధేయేనోప భాగధేయేనేతి భాగధేయేన ఉపధావతి భావతి తౌ ఏవాస్మై అన్నం అన్నం ప్రయచ్ఛతః యచ్ఛతోన్నాదః అన్నాద ఇత్యన్నాదః భవత్యపాంచ ఔషధీనా ఔషధీనాంచ సంధౌ సంధావితి సంధౌ ఆలభత ఉభయస్య ఉభయస్యావరుధ్యై అవరుధ్యై విశాఖః ఇత్యవరుధ్యై విశాఖో యూపః విశాఖ ఇది విశాఖః యూపో భవతి భవతి ద్వే ద్వేహి ద్వే ఇది ద్వే ఏతే ఏతే దేవతే ఏతే ఇత్యేతే దేవతే ఇతి దేవతే సమృద్ధ్యా ఇతి సమృద్ధ్యై మైత్రగ్గ శ్వేత శ్వేతమాలభేత భేతవారుణం వారుణం కృష్ణం జ్యోగామయావి యోగామయావి యోగామయావి తిజ్యోక్ ఆమయావి మైత్రః మైత్రో భవతి మిత్రేణ మిత్రేణైవ ఏవాస్మై వరుణం వరుణగం శమయతి శమయతి యత్ వారుణః వారుణః సాక్షాత్ సాక్షాదేవ సాక్షాదితి సాక్షాత్ ఏనం వరుణ పాశాత్ వరుణ పాశాదితి వరుణ పాశాత్ ఉతయతి ఇతాసుర్భవతి భవతి జీవతి పూర్ణాహుతి సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతి అస్యామేవ ప్రతిష్ఠతి నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా.
Ooh.